नमो वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः गत्वा सान्दीपिनि मथ चतुषष्टिमात्रैरगोभि सर्वज्ञस्त्वं सहमुसरिना सर्वविद्या गृहीत्वा पुत्रं नष्टम् यमनिलयनादाहृदम् दक्षिणार्थम् दत्त्वा तस्मै निजगुरमगानादयम् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुवसुदृशप्रेमभारप्रण कारुण्येन त्वमपि विवश प्राहिणोरुद्धवन्तम् किञ्जामुष्मै परमसुहृदे भक्तवैयायतासाम् भक्त्युद्रेगम् सकलभुवने दुर्लभम् दर्शयिष्यन् त्वन्माहात्म्यप्रथिमपिशुनम् गोकुलं प्राप्य सायम् त्ववार्ताभिन्ब्यहुस रमया मासनन्दम् यशोदा प्रादर्दृष्ट्वा मणिमयरथं शङ्किदा पङ्गजाक्ष्या श्रुत्वा प्राप्तम् भवदनुजरम् त्यक्तकार्या समीयु दृष्ट्वा जैनम् त्वदुवमलसर्वेशभूषाभिरामम् स्मृत्वा स्मृत्वा तवभिलसिदानुच्यगैस्तानिदानी रुग्धा वा कथमपि पुनर्जलदाम् वाजमोजु अप्यलं विस्मरन्द्या श्रीमन् किं त्वम् पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्दो नगरसुदृशाम् आ हरे नाथपाया आश्लेषाणाम् अमृतबपुषो हन्तदे चुम्बनानाम् उन्मादानाम् कुहबजसाम् का विस्मरे कान्तका रासक्रीडालितं विष्णकल् केशभाषं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गम् कारुण्याते सहदभिसमालिङ्गितं दर्शयेदि प्रेमोन्मादाल् भुवनमदनत्वप्रिया एवं प्रायै विवशभजनै गोबिकास्ता त्वत्सन्देशै प्रकृतिमनै